वक्ष्ये प्रपञ्चशून्यत्वम् शशिशृङ्गेण समेतम् दुर्लभं सर्वलोकेषु सावधानमना शृणु। इदं प्रपञ्चं यत्किञ्चिद्यः शृणोति च पश्यति दृश्यरूपं च दृग्रूपं सर्वं शशविषाणवत् भूमिरापो नलो वायुः खं मनो बुद्धिरेव च गमन्कारश्च तेजश्च सर्वं शशविषाणवत् नाशजन्म च सत्यं च लोकं भुवनमण्डलम् पुण्यं पापं जयो मोहः सर्वं शशविषाणवत् कामक्रोधौ लोभं मोहौ मभमोहौ रतिधृति गुरुशिष्योपदेशादि सर्वं शशविषाणवत् अहं त्वं जगदित्यादि आदिरन्तिमध्यमम् भूतं भव्यं वर्तमानं सर्वं शशविषाणवत् स्थूलदेहं सूक्ष्मदेहं कारणं कार्यमव्ययम् दृश्यं च दर्शनं किञ्चित् सर्वं शशविषाणवत् भोक्ता भोज्यं भोगरूपं लक्ष्यलक्षणमद्वयम् शमो विचारः सन्तोषः सर्वं शशविषाणवत् यमं च नियमं चैव प्राणायामादिभाषणम् गमनं चलनं चित्तं सर्वं शशविषाणवत् श्रोत्रं नेत्रं गात्रगोत्रं गुह्यं जाड्यं हरिशिवः आदिरन्तो मुमुक्षा च सर्वं शशविषाणवत् जनेनेन्द्रियं च तन्मात्रं कर्मेन्द्रियगणं च यत् जग्रत्स्वप्नसुषुप्तादि सर्वं शशविषाणवत् चतुर्विंशतितत्त्वं च साधनानां चतुष्टयं सजातीयं विजातीयं सर्वं शशविषाणवत् सर्वलोकं सर्वभूतं सर्वधर्मं सतत्वकं सर्वाविद्या सर्वविद्या सर्वं शशविषाणवत् सर्ववर्हति चित्ते च यद्यत् संकल्प्यते क्वचित् बुद्ध्या निश्चीयते यच्च सर्वं शशविषाणवत् यद्यवाचामकरोति निर्द्यं नित्यमितं वचः यद्यविचार्यते चित्ते सर्वं शशविषाणवत् शिवः संहरते नित्रं वश्युपाति जगत्त्रयम् शिवो रक्षति मादित्य सर्वसुजति लोभन्वय सर्वं शशविषाणवत् चिरोनित्यति यज्ञस्ति पाशयत्यदीपाशयम् संसार इति यावान्ता सर्वं शशविषाणवत् लग्यदस्ति तुरा
शिशुं न वदेदेदमत्तं ककररं गवर् यः शुरुति रहस्यं वैदम् ऐमधवतीश्वर सर्ववेदान्त सिद्धान्तन् सर्वशास्त्रार्थनिर्णयः सर्वजीवत्व सद्भावं सर्वं शशविषाणवद्भान् यद्यत् संवेद्यते किञ्चित् यद्यज्जगति दृश्यते यद्यत् शृणोति गुरुणा सर्वं शशविषाणवद्भुम् यद्यत् ध्यायति चित्ते च यद्यत् संकल्प्यते क्वचित् निश्चीयते यच्च सर्वं शशविषाणवद्भुम् यद्यदात्मेति निर्णीतं यद्यन्नित्यमितं वचः यद्यद्विचार्य चित्ते सर्वं शशविषाणवद्